श्री श्री रुद्र ने पूछा कि हे प्रभु, मनुष्य किस मंत्र का जप करके इस अथाह संसार सागर से पार हो सकता है। आप जप करने योग्य उस श्रेष्ठ मंत्र को मुझे बताएं। तो श्री हरि ने कहा, हे रुद्र, परम ब्रह्म परमात्मा नित्य परमेश्वर भगवान विष्णु की सहस्र नाम से स्तुति करने पर मनुष्य भवसागर को पार कर सकता है। हे वृषभ ध्वज, मैं उस पवित्र श्रेष्ठतम और जप करने योग्य विष्णु सहस्र नाम को कहता हूँ। वह समस्त पापों को विनष्ट करने वाला स्तोत्र है। आप उसे ध्यान होकर सुने। ओम वासुदेवो महाविष्णुर्वामनो वासवो वसुः बालचंद्र निभो बालो बलभद्रो बलाधिपः बलिबन्धन कृद्वेदाः वरेण्या वेदवित् कविः वेदकर्ता वेदरूपो वेद्यो वेदपरिप्लुतः वेदांगवेत्ता वेदेशो बलाधारो बलार्दनः अविकारो वरेशश्च वरुणो वरुणाधिपः वीरः च बृहद्वीरो वन्दितः परमेश्वरः आत्मा च परमात्मा च प्रत्यागात्मा वियत्परः पद्मनाभः पद्मनिधिः पद्महस्तो गदाधरः परमः परभूतश्च पुरुषोत्तम ईश्वरः पद्मजङ्घः पुण्डरीकः पद्ममालाधरः प्रियः पद्माक्ष पद्मगर्भश्च पर्जन्यः पद्मसंस्थितः अपारः परमार्थश्च पराणां च परः प्रभुः पण्डितः पण्डितेभ्यश्च पवित्रः पापमर्दकः शुद्धः प्रकाशरूपश्च पवित्रः परिरक्षकः विपाशावर्जितः पाद्यः पुरुषः प्रकृतिः तथा प्रधानः पृथिवीपद्मं पद्मनाभः प्रदः सर्वेशः सर्वगः सर्वः सर्ववित् सर्वदा सुरः सर्वस्य जगतो धाम सर्वदर्शी च सर्वभृत् सर्वानुग्रहकृद्येवः सर्वभूतहृदि स्थितः सर्वपूज्यश्च सर्वाद्यः सर्वदेव नमस्कृतः सर्वस्य जगतो मूलं सकलो निष्कलो नलः सर्वगोप्ता सर्वनिष्ठः सर्वकारणकारणं सर्वधेयः सर्वमित्रः सर्वदेवस्वरूपधृक् सर्वाध्यक्षः सुराध्यक्षः सुरासुरनमस्कृतः दुष्टानां चासुराणां च सर्वदा घातकोऽन्तकः सत्यपालश्च सन्नाभः सिद्धेशः सिद्धवन्दितः सिद्धसाध्यः सिद्धसिद्धः साध्यसिद्धो हृदीश्वरः शरणं जगतश्चैव श्रेयः क्षेमस्थैव च शुभकृच्छोभनः सौम्यः सत्यसत्यपराक्रमः सत्यस्थः सत्यसङ्कल्पः सत्यवित् सत्यदस्तथा धर्मो धर्मी च कर्मी च सर्वकर्मा विवर्जितः कर्मकर्ता च कर्मैव क्रियाकार्यं तथैव च श्रीपतिर्नृपतिः श्रीमान् सर्वस्य पतिरुर्जितः सदेवानां पदैश्च वृष्णीनां पतिरीडितः पतिर्हिरण्यगर्भश्च त्रिपुरान्तपतिस्तथा सते स देवानां पतिश्चैव वृष्णीनां पतिरीडितः पतिर्हिरण्यगर्भस्य त्रिपुरान्तपतिस्तथा
पशूनां च पतिः प्रायो वसूनां पतिरेव च पतिराखण्डलस्यैव वरुणस्य पतिस्तथा वनस्पतीनां च पतिर्निलयः पतिस्तथा अनलस्य पतिश्चैव यमस्य पतिरेव च कुबेरस्य पतिश्चैव नक्षत्राणां पतिः तथा औषधीनां पतिश्चैव वृक्षाणां च पतिः तथा नागानां पतिर्कस्य दक्षस्य पतिरेव च सुहृदां च पतिश्चैव नृपाणां च पतिः तथा गन्धर्वाणां पतिश्चैव असूनां पतिरुत्तमः पर्वतानां पतिश्चैव निम्नगानां पतिस्तथा सुराणां च पतिः श्रेष्ठः कपिलस्य पतिस्तथा लतानां च पतिश्चैव वीरुधां च पतिस्तथा मुनीनां च पतिश्चैव सूर्यस्य पतिरुत्तमः पतिश्चन्द्रमसः श्रेष्ठः शुक्रस्य पतिरेव च ग्रहाणां च पतिश्चैव राक्षसानां पतिस्तथा किन्नराणां पतिश्चैव द्विजानां पतिरुत्तमः सरितां च पतिश्चैव समुद्राणां पतिस्तथा सरसां च पतिश्चैव भूतानां च पतिस्तथा वेतालानां पतिश्चैव कूष्माण्डानां पतिस्तथा पक्षिणां च पतिः श्रेष्ठः पशूनां पतिरेव च महात्मा मंगलो मेयो मंदरो मंदरेश्वरः मेरुर्माता प्रमाणं च माधवो मलवर्जितः मालाधरो महादेवो महादेवेन पूजितः महाशान्तो महाभागो मधुसूदन एव च महावीर्यो महाप्राणो मार्कण्डेयर्षिवन्दितः मायात्मा मायया बद्धो मायया तु विवर्जितः मनुस्तुतो मुनिर्मैत्रो महानासो महाहनुः महाबाहुर्महादान्तो मरणेन विवर्जितः महावक्त्रो महात्मा च महाकायो महोदरः महापादो महाग्रीवो महामानी महामनः महागतिर्महाकीर्ति महारूपो महासुरः मधुश्च माधवश्चैव महादेवो महेश्वरः मखेज्यो मखरूपी च माननीयो मखेश्वरः महावातो महाभागो महेशोऽतीतमानुषः मानवश्च मनुश्चैव मानवानां प्रियङ्करः मृगश्च मृगपूज्यश्च मृगाणां च पतिस्तथा बुधस्य च पतिश्चैव बृहस्पतेः पतिः शनैश्चरैश्चैव राहुः केतुः पतिस्तथा लक्ष्मणो लक्षणश्चैव लम्बौष्ठो ललितस्तथा नानालङ्कारसंयुक्तो नाचानन्दनचर्चितः नानारसोज्ज्वलद्वक्त्रो नानापुष्पोपशोभितः रामो रमापतिश्चैव सभार्यः परमेश्वरः रत्नदो रत्नहर्ता च रूपी रूपविवर्जितः महारूपोग्ररूपश्च सौम्यरूपस्तथैव च नीलमेघनिभः शुभशुद्धः कालमेघनिभस्तथा धूमवर्णः पीतवर्णो नानारूपो ह्यवर्णकः विरूपो रूपदश्चैव शुक्लवर्णस्तथैव च सर्ववर्णो महायोगी याज्ञो यज्ञकृदैव च सुवर्णवर्णवांश्चैव सुवर्णाख्यतस्थैव च सुवर्णावयश्चैव सुवर्णस्वर्णमेखलः सुवर्णस्य प्रदाता च सुवर्णेशस्तथैव च
सुवर्णस्य प्रियश्चैव सुवर्णाढ्यस्तथैव च सुपर्णी च महापर्णी सुपर्णस्य च कारणं वैनतेयस्तथादित्य आदिरादिकरः शिवः कारणं महत्तश्चैव प्रधानस्य च कारणं बुद्धीनां कारणं चैव कारणं मनस्तथा कारणं चेतसश्चैव अहंकारस्य कारणं भूतानां कारणं तद्वत् कारणं च विभावसहु आकाश कारणं तद्वत् पृथिव्याः कारणं परम् अंडस्य कारणं चैव प्रकृतेः कारणं तथा देहस्य कारणं चैव चक्षुश्चैव कारणं श्रोत्रस्य कारणं तद्वत् कारणं च त्वचस्तथा जिह्वायाः कारणं चैव प्राणस्यैव च कारणं हस्तयोः कारणं तद्वत् पादयोः कारणं तथा वाचश्च कारणं तद्वत् पायोश्चैव तु कारणम् इन्द्रस्य कारणं चैव कुबेरस्य च कारणं यमस्य कारणं चैव ईशानस्य च कारणं यक्षाणां कारणं चैव रक्षसां कारणं परम् नृपाणां कारणं श्रेष्ठं धर्मस्यैव तु कारणं जन्तूनां कारणं चैव वसूनां कारणं परम् मनूनां कारणं चैव पक्षिणां कारणं परम् मुनीनां कारणं श्रेष्ठं योगिनां कारणं परम् सिद्धानां कारणं चैव यक्षाणां कारणं परं कारणं किन्नराणां च गन्धर्वाणां च कारणं नदानां कारणं चैव नदीनां कारणं परं कारणं च समुद्राणां वृक्षाणां कारणं तथा कारणं विरुधा चैव कारणं विरुधां चैव लोकानां कारणं तथा पातालकारणं चैव देवानां कारणं तथा सर्पाणां कारणं चैव श्रेयसां कारणं तथा पशूनां कारणं चैव सर्वेषां कारणं तथा देहात्मा चेन्द्रियात्मा च आत्मा बुद्धिस्तथैव च मनसश्च तथैवात्मा चात्महंकार चेतसः जागृतः स्वपतश्चात्मा महदात्मा परस्तथा प्रधानस्य परात्मा च आकाशात्मा ह्यपां तथा पृथिव्याः परमात्मा च रसस्यात्मा तथैव च गन्धस्य परमात्मा च रूपस्यात्मा परस्तथा शब्दात्मा चैव वागात्मा स्पर्शात्मा पुरुस्तथा श्रोत्रात्मा च त्वगात्मा च जिह्वात्मा परमस्तथा घ्राणात्मा चैव हस्तात्मा पादात्मा परमस्तथा उपस्थस्य तथैवात्मा पायवात्मा परमस्तथा इन्द्रात्मा चैव ब्रह्मात्मा रुद्रात्मा च मनोस्तथा तक्ष प्रजापतेरात्मा सत्यात्मा परमस्तथा ईशात्मा परमात्मा च रौद्रात्मा मोक्ष विद्यतिः यत्नवांश्च तथा यत्नश्चर्मी खड्गी मुरान्तकः ह्रीपर्वतनश्शीलश्च यतीनां च हिते रतः यतिरूपी च योगी च योगिध्येयो हरिषतः संविमेधा च कालश्च ऊष्मा वर्षा मतिस्तथा संवत्सरो मोक्षकरो मोहप्रध्वंसकस्तथा मोहकर्ता च दुष्टानां माण्डव्यो बड़वामुखः सर्वतः कालकर्ता च गौतमो भृगरङ्गिराः अत्रिर्वसिष्ठः पुलः पुलस्तस्य कुत्स एव च याज्ञवल्क्यो देवलश्च व्यासश्चैव पराशरः सर्मदश्चैव गाङ्गेयो ऋषिकेशो बृहश्रवः केशवः क्लेशहन्ता च
सुकर्णः कर्णवर्जितः नारायणो महाभागः प्राणस्य प्रतिरेव च अपानस्य पतिश्चैव व्यानस्य पतिरेव च उदानस्य पतिः श्रेष्ठः समानस्य पतिस्तथा शब्दस्य च पतिः श्रेष्ठः स्पर्शस्य पतिरेव च रूपाणां च पतिश्चाद्यः खड्गपाणिर्हलायुधः चक्रपाणिः कुण्डली च श्रीवत्साङ्कस्तथैव च प्रकृतिः कौस्तुभग्रीवः पीताम्बरधरस्तथा सुमुखो दुर्मुखश्चैव मुखेन तु विवर्जितः अनन्तोऽनन्तरूपश्च सुनखः सुरमन्दरः सुकपोलो विभुर्जिष्णुर्भ्राजिष्णुर्चेषुधिस्तथा हिरण्यकशिपोर्हन्ता हिरण्याक्ष विमर्दकः निहन्ता पूतनायाश्च भास्करान्त विनाशनः केशिनो दलनश्चैव मुष्टिकस्य विमर्दकः कंसदानवभेत्ता च चाणूरस्य प्रमर्दकः अरिष्टस्य निहन्ता च अक्रूरप्रिय एव च अक्रूरः क्रूररूपश्च अक्रूरप्रियवन्दितः भगः भगवान् भानुः तथा भागवतः स्वयम् उद्भवश्चोद्भवस्येषो युद्धवेन विचिन्तितः चक्रधृक् चञ्चलश्चैव चलाचल विवर्जितः अहङ्कारोपमश्चिन्तं गगनं पृथिवी जलं वायुश्चक्षुर्तथा श्रोत्रं जिह्वा च घ्राणमेव च वाक्पाणिपादजवनः पायुपस्तथैव च शङ्करश्चैव सर्वश्च शान्तिदः शान्तिकृन्नरः भक्तप्रियस्तथा भर्ता भक्तिमान् भक्तिवर्धनः भक्तस्तुतो भक्तपरः कीर्तिदः कीर्तिवर्धनः कीर्तिदीप्ति क्षमाकान्तिर्भक्तश्चैव दयापरा दानं दाता च कर्ता च देवदेव प्रियः शुचिः शुचिमान् सुखदो मोक्षः कामश्चार्थः सहस्रपात् सहस्रशीर्षा वेद्यश्च मोक्षद्वारं तथैव च प्रजाद्वारं सहस्राक्षः सहस्रकर एव च शुक्रश्च सुकिरीटी च सुग्रीवा कौस्तुभस्तथा प्रद्युम्नश्चानिरुद्धश्च हयग्रीवश्च सुकरः शुक्रश्च सुकिरीटी च सुग्रीवः कौस्तुभस्तथा प्रद्युम्नश्चानिरुद्धश्च हयग्रीवश्च सुकरः मत्स्यः परशुरामश्च प्रह्लादो बलिरेव च शरण्यश्चैव नित्यश्च बुद्धो मुक्ता शरीरभृत् खरदूषणहन्ता च रावणस्य प्रमर्दनः सीतापतिश्च वर्धिष्णुर्भरतश्च तथैव च कुम्भेन्द्रजिह्नहन्ता च कुम्भकर्णप्रमर्दनः नरान्तकान्तकश्चैव देवान्तकविनाशनः दुष्टासुरनिहन्ता च शम्बरारिस्तथैव च नरकस्य निहन्ता च त्रिशीर्षस्य विनाशनः यमलार्जुनभित्ता च तपोहेतकरस्तथा वादित्रं चैव वाद्यं च बुद्धश्चैव वरप्रदः सारः सारप्रियः सौरः कालहृन्तुर्निकर्तनः अगत्यो देवलश्चैव नारदो नारदप्रियः सारः सारप्रियः सौरः कालहन्त्रिनृकन्तनः अगस्त्यो देवलश्चैव नारदो नारदप्रियः प्राणोपानस्तथा व्यानो रजः सत्त्वं तमः शरत् उदानश्च समानश्च भेषजं च भिषक् तथा कूटस्थः स्वक्षरूपश्च सर्वदेव विवर्जितः चक्षुरिन्द्रियहीनश्च वागीन्द्रियविवर्जितः हस्तेन्द्रियविहीनश्च पादाभ्यां च विवर्जितः पायुपस्थविहीनश्च महातापविवर्जितः प्रबोधेन विहीनश्च बुद्ध्या चैव विवर्जितः चेतसा विगतश्चैव प्राणेन च विवर्जितः अपानेन विहीनश्च व्यानेन च विवर्जितः उदानेन विहीनश्च समानेन विवर्जितः
आकाशेन विहीनश्च वायुना परिवर्जितः अग्निना च विहीनश्च उदकेन विवर्जितः पृथिव्या च विहीनश्च शब्देन च विवर्जितः स्पर्शेन च विहीनश्च सर्वरूप विवर्जितः रागेण विगतश्चैव अधेन परिवर्जितः शोकेन रहितश्चैव वचसा परिवर्जितः रजो विवर्जितश्चैव विकारैः षडभिर्वेच कामेन वर्जितश्चैव क्रोधेन परिवर्जितः लोभेन विगतश्चैव दम्भेन च विवर्जितः सूक्ष्मश्चैव सुसूक्ष्मश्च स्थूलात् स्थूलतरस्तरस्तथा सूक्ष्मश्चैव सुसूक्ष्मश्च स्थूलात् स्थूलतरस्तथा विशारदो बलाध्यक्षः सर्वस्य शोभकस्तथा प्रकृते शोभकश्चैव महतः शोभकस्तथा भूतानां शोभकश्चैव बुद्धश्च शोभकस्तथा इन्द्रियाणां शोभकश्च विषयो शोभकस्तथा ब्रह्मणा शोभकश्चैव रुद्रस्य शोभकस्तथा अगम्यश्च क्षुरादश्च श्रोत्रागम्यस्तथैव च त्वचा न गम्य कुर्मश्च जिह्वाग्राहस्तथैव च घ्राणेन्द्रियगम्य एव वाचाग्राहस्तथैव च अगम्यश्चैव पाणिभ्यां पदागम्यस्तथैव च अग्राह्यो मनश्चैव बुद्धया ग्राह्यो हरिस्तथा अहं बुद्धया तथा ग्राह्य चेतसा ग्राह्य एव च शङ्खपाणिश्च वाह्यश्च गदापाणि तथैव च शाङ्गपाणिश्च कृष्णाश्च ज्ञानमूर्तिः परन्तपः तपस्वी ज्ञानगम्यो हि ज्ञानी ज्ञानविदेव च ज्ञेयश्च ज्ञेयहीनश्च ज्ञप्तिश्चैतन्यरूपकः भावो भाव्यो भवकरो भावनो भवनाशनः गोविन्दो गोपतिर्गोपः सर्वगोपी सुखप्रदः गोपालो गोकतिश्चैव गोमतिर्गोधरस्तथा उपेन्द्रश्च नरसिंहश्च शौरिश्चैव जनार्दनः आरणेयो बृहद्भानुर्बृहद्दीप्तिस्तथैव च दामोदरस्त्रिकालश्च कालज्ञ कालवर्जितः त्रिसन्ध्यो द्वापरं त्रेता प्रजाद्वारं त्रिविक्रमः विक्रमो दण्डहस्तश्च वेकदण्डी त्रिडङ्गधृक् सामभेतस्तथोपयः सामरूपी च सामगः सामवेदो ह्यथर्वश्च सुकृतासूतरूपणः अथर्ववेदविदिच्छैव याथर्वाचार्य एव च ऋग्रूपी चैव ऋग्वेद ऋग्वेदेषु प्रतिष्ठितः यजुर्वेत्ता यजुर्वेदो यजुर्वेदविदेकपात् बहुपाच सुपाच्चैव तथैव च सहस्रपात् चतुष्पाच्च द्विपाच्चैव स्मृतिर्नन्योत्यमो बली सन्यासी चैव सन्याश्च चतुराश्रम च एव च ब्रह्मचारी गृहस्थस्य वानप्रस्थश्च भिक्षुकः ब्राह्मणक्षत्रियो वैश्यः शूद्रो वर्णस्तथैव च शीलधः शीलसम्पन्नो दुःशील परिवर्जितः मोक्षोऽध्यात्मसमाविष्टः स्तुतिस्तोता च पूजकः पूज्यो वाक्करणं चैव वाच्यं चैव वाचकः वेत्ता व्याकरणं चैव वाक्यं चैव च वाक्यवेत् वाक्यगम्यस्थिर्वासी तीर्थस्तीर्थी च तीर्थवृत् तीर्थादिभूतः सांख्यश्च निरुक्तं त्वधिदैवतं प्रणवः प्रणवश्च प्रणवेन प्रवन्दितः प्रणवेन च लक्ष्यो वै गायत्री च गदाधरः शालग्रामनिवासी च शालग्रास्तं शालग्रामस्तथैव च जलशायी योगशायी शेषशायी कुशेशयः महिर्भर्ता च कार्यं च कारणं पृथ्वीधरः प्रजापतिः शाश्वतश्च काम्य कामयिता विराट सम्राट पूषा तथा स्वर्गो रथस्थः सारथिर्बलं धनी धनप्रदो धन्यो यादवानां हिते रतः अर्जुनस्य प्रियश्चैव ह्यर्जुनो भीम एव च पराक्रमो दुर्विर्विशः सर्वशास्त्रविशारदः सारस्वतो महाभीष्मः पारिजातहरस्तथा अमृतस्य प्रदाता च क्षीरोदः क्षीरमेव च इन्द्रात्मजस्तस्य गोप्ता गोवर्धनरस्तथा कंसस्य नाशनस्तद्धस्तिपो हस्तिनाशनः
शिपिविष्टः प्रसन्नश्च सर्वलोकर्तिनाशनः मुद्रो मुद्राकरश्चैव सर्वमुद्रा विवर्जितः देही देहस्थितश्चैव देहस्य च नियामकः श्रोता श्रोत्रनियन्ता च श्रोतव्यशरणं तथा तक्तिस्थश्च स्पर्शयित्वा स्पर्श्यं च स्पर्शनं तथा तक्तिस्थश्च स्पर्शयित्वा स्पर्श्य च स्पर्शनं तथा रूपदृष्टा च चक्षुस्थो नियन्ता चक्षुषस्तथा दृश्यं चैव तु जिह्वास्थो रसज्ञश्च नियामकः घ्राणस्थो घ्राणकृद्ध्राता घ्राणेन्द्रिय नियामकः वाक्स्थो वक्त च वक्तव्यो वचनं वाङ्नियामकः प्राणिस्थः शिल्पकृच्छिल्पो हस्त्ययोश्च नियामकः पदव्यश्चैव गन्ता च गन्तव्यं गमनं तथा नियन्ता पादयोश्चैव पाद्यभाग च विसर्गकृत् विसर्गस्य नियन्ता च ह्युपस्थः सुखं तथा नियन्ता पादयोश्चैव पाद्यभाग च विसर्गकृत् विसर्गस्य नियन्ता च ह्युपस्थः सुखं तथा उपस्थस्य नियन्ता च तदानन्दकरश्च शत्रुघ्नकार्तवीर्यश्च दत्तात्रेयस्तथैव च अलर्कस्य हितश्चैव कार्तवीर्यनृकन्तनः कालनेमिर्महानेमिर्मेघो मेघपतिस्तथा अन्नप्रदोन्नरूपी च यानन्दो नन् प्रवर्तकः धूमकृद्धूमरूपश्च देवकी पुत्र उत्तमः देवक्यानन्दनो नन्दो रोहिण्याः प्रिय एव च वसुदेव प्रियश्चैव वसुदेव सुतस्तथा दन्दुर्भिहासरूपश्च पुष्पहासस्तथैव च अट्टहासप्रियश्चैव सर्वाध्यक्षरः अच्युतश्चैव सत्येशः सत्यायाश्च प्रियो वरः रुक्मणश्च प्रतिश्चैव रुक्मण्या वल्लस्तभस्तदा गोपीनां वल्लभश्चैव पुण्यश्लोकस्य विश्रुतः वृषाकपिर्यमो गुह्यो मकुलश्च बुधस्तदा राहुः केतुर्ग्रहो ग्राहो गजेन्द्रमुखमेलकः ग्राहस्य विनिहन्ता च ग्रामणी रक्षकस्तदा किन्नरश्चैव सिद्धश्च छन्दः स्वच्छन्द एव च विश्वरूपो विशालाक्षो दैत्यसूदन एव च अनन्तरूपो भूतस्थो देवदानवसंस्थितः सुसुप्तिश्च स्थानं स्थानान्त एव च जगत्तश्चैव जागर्ता स्थानं जागरितं तथा स्वप्नस्थ स्वप्नवित् स्वप्नस्थानं स्वप्नस्तथैव च जाग्रत्तस्वप्नसुषुप्तश्च विहीनो वै चतुर्थकः विज्ञानं वैद्यरूपं च जीवो जीवयिता तथा भुवनाधिपतिश्चैव भुवनानां नियामकः पातालवासी पातालं सर्वज्वरविनाशनः परमानन्दरूपी च धर्माणां च प्रवर्तकः सुलभो दुर्लभश्चैव प्राणायामपरस्तथा प्रत्याहारोद्धारकश्च प्रत्याहारकरस्तथा प्रभाकान्तियस्तथा ह्यार्चिः शुद्धस्फटिकसन्निभः अग्राहश्चैव गौरश्च सर्वसूचिरभिष्टुतः वषट्कारो वषड्वौषट् स्वधा स्वाहारतिस्तथा पक्तानन्दिता भोक्ता बोद्धा भाविता तथा ज्ञानात्मा चैव देहात्मा भूमा सर्वेश्वरेश्वरः नन्दी नदी च नन्दीशो भारस्तुर्नाशनः चक्रपा श्रीपतिश्चैव नृपाणां चक्रवर्तीनाम् ईशश्च सर्वदेवानां द्वारका संस्थितस्तथा पुष्कर पुष्कराध्यक्षः पुष्करादीप एव च भरतो जानको जन्यो सर्वकार विवर्जितः निराकारो निर्निमित्तो निराङ्को निराश्रयः इति नाम सहस्रं तमे वृषभध्वजकीर्तितं देवस्य विष्णुरोशिष्यस्य सर्वपापविनाशनम् इति नाम सहस्रं ते वृषभध्वजकीर्तितं देवस्य विष्णुरीशस्य सर्वपापविनाशनं पठन् द्विजश्च विष्णुस्त्वं क्षत्रियो जयमाप्नुयात् वैश्यो धनं सुखं शूद्रो विष्णुभक्ति समन्वितः। हे वृषभध्वज, मैंने सर्व पाप विनाशक जगदीश्वर देवादिदेव विष्णु के इस सहस्र नाम को जो कीर्तन किया है,
इसका पाठ करने से ब्राह्मण विष्णु तत्व अर्थात विष्णु स्वरूप, क्षत्रिय विजय, वैश्य धन और सुख, और शूद्र विष्णु की भक्ति प्राप्त करता है। ओम विष्णुवाय नमः। जय प्रभु। जय जय प्रभु।